ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकीं प्रक्रियां पठन्तः स्मः। वैदिकी प्रक्रिया इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमस्य अध्यायस्य समाप्तिः अभूत्। प्रथमस्य अध्यायस्यापि अस्माकं क्रमे द्वितीयः पाठः तत्र सम्पन्नतां गतः। तत्र गते पाठे सर्वादौ अस्माभिः वार्तिकम् एकं पठितं वृषण्वस्वश्वयोः इति। वसु इति शब्दः अश्व इति शब्दः च यः वर्तते तस्मिन् शब्दे परतः वृषन् इति यः शब्दः नकारान्तः तस्यापि भसंज्ञा भवति इति। सुप्नियन्तं पदम् इत्यनेन प्राप्तायाः पदसंज्ञायाः बाधार्थम् इदं वार्तिकं भसंज्ञाविधायकम् अत्र आरभ्यते। ततः तत्र उदाहरणानि अस्माभिः दृष्टानि। वृषन् वर्षुकं वसु यस्य सः वृषण् वसुः इति उदाहरणं दृष्टं। ततश्च वृषा अश्वो यस्यासौ वृषणश्वः इति उदाहरणान्तरं च दृष्टं। तत्रोक्तं ग्रन्थकारेण इहान्तरवर्तिनीं विभक्तिमाश्रित्य पदत्वे सति नलोपः प्राप्तः भत्वाद् वार्यते। नाम नलोपस्य वारणाय इदम् अत्र आरब्धम् इति। अतः च तत्र उक्तम् अतएव पदान्तस्य इति अणत्वनिषेधोऽपि न इति उक्तम्। अल्लोपो नः इति अल्लोपोऽपि न अनङ्गत्वात्। नाम एतावन्ति तत्र अस्माभिः कार्याणि भसंज्ञाविधानेन साधितानि। ततः अग्रे तत्र सूत्रम् अस्माभिः पठितम् अयस्मयादीनि छन्दसि इति। तत्रोक्तम् एतानि छन्दसि साधूनि। नाम अयस्मयादि कश्चन गणः कृतः वर्तते। तत्र पठिताः शब्दाः ये सन्ति ते तानि छन्दसि साधूनि इति मन्यन्ते। तत्र अपि च तत्र उक्तं भपदसंज्ञाधिकारात् यथा योग्यं संज्ञाद्वयं बोध्यम् इति। अत्र च वार्तिकमेकं पठितम् उभयसंज्ञान्यपीति वक्तव्यं। नाम वार्तिककृता अयं विषयः अस्माकं कृते नाम अस्माकं कृते अस्य विषयस्य स्पष्टता क्रियते। नाम अत्र भसंज्ञा इत्येव न पदसंज्ञा इत्येव न यथालक्ष्यम् अथवा यथालक्ष्यानुरोधं प्रकृते उभयसंज्ञानि अपि इमानि अयस्मयादीनि भवन्ति इति। अयस्मयादीनि शब्दस्वरूपाणि भवन्ति इति वार्तिककृता तत्र स्पष्टतायै यदुक्तं भाष्ये अथवा यदुक्तं भाष्यकारेण वार्तिकं पुरस्कृत्य तदत्र ग्रन्थकर्त्रा इत्थम् उपस्थापितं। स सुष्टुभा सर्वतागणेन इति उदाहरणं तत्र स्वीकृतं। तत्र उक्तं पदत्वात् कुत्वं भत्वात् जष्ट्वा भावः। पदत्वमपेक्षितं पदत्वाश्रितं कुत्वं कृतं भत्वात् जष्ट्वा भावः च कृतः इति। जष्ट्वविधानार्थायाः पदसंज्ञायाः भत्वसामर्थ्येन बाधा इत्युक्तं। ततः नैनं हिन्वन्त्यपि वाजिनेषु इति उदाहरणं दृष्टं। तत्र उक्तम् अत्र पदत्वात् जष्ट्वं भत्वात् कुत्वा भावः इति। एतावत् पठित्वा ततः परं तत्र पूर्वं पठितं सूत्रम् एकमत्र स्मृतं
प्रसङ्गानुरोधेन ते प्राग्धातोः तत्र ते नाम के गत्युपसर्गसंज्ञाः ये भवन्ति ते धातोः प्राक् प्रयुज्यन्ते इत्युक्तम्। ततः उक्तं छन्दसि परेऽपि वेदे तु परतोऽपि प्रयुज्यन्ते इत्युक्तम्। अपि च तत्रैव सूत्रान्तरं पठितं व्यवहिताश्च इति। नाम तत्र गत्युपसर्गसंज्ञकाश्छन्दसि परे प्रयोक्तव्याः इत्युक्तम्। अपि च व्यवहिताश्च इत्यनेन व्यवहिताः अपि गत्युपसर्गसंज्ञाः प्रयोक्तव्याः इति सूत्रद्वयं पठित्वा युगपदेव उदाहरणं तत्र उपस्थापितं। हरिभ्यां या ह्योक आमन्द्रैरिन्द्रहरिभिर्याहि। अत्र परतः अपि प्रथमं वाक्यं यद्वर्तते तत्र उपसर्गस्य परतः प्रयोगः अपि दर्शितः। द्वितीये वाक्ये तु अत्र अव्यवहितत्वेनापि प्रयोगः प्रदर्शितः अस्मिन् वेदोदाहरणे इति। ततः सूत्रं पठितम् इन्धि भवतिभ्याञ्च इति। तत्र किदादेशविधायकम् इदं सूत्रं तत्र अतिदेशप्रकरणात् उद्धृत्य अत्र पठितम्। आभ्यां परः अपिल्लिट् कित् स्यात् इति। समीधे दस्युहन्तमं पुत्र ईधे अथर्वणः ततः बभूव। इमानि उदाहरणानि साधितानि। ततः उक्तम् इदं प्रत्याख्यातम्। कुतः प्रत्याख्यातं? तत्र भाष्यस्य वचनमेव तत्र लिखितम्। इन्धेश्छन्दो विषयत्वात् भुवो वुको नित्यत्वात् ताभ्यां लिटः किद्वचन आनर्थक्यम् इति। एतस्य च वचनस्य अस्माभिः भाष्यं पुरस्कृत्य समन्वयनं गते पाठे कृतम्। इत्येवञ्च प्रथमे अध्याये यावान् विशेषः वेदसम्बद्धः उक्तः सः सर्वोऽपि विषयः अत्र अस्माभिः चर्चितः अभूत्। एवञ्च प्रथमस्य अध्यायस्य अस्माकं क्रमे द्वितीयः एषः पाठः गतपाठः प्रवृत्तः। अधुना तावत् अस्मत्क्रमे अस्य प्रकरणस्य नाम वैदिकी प्रक्रिया इत्याख्यस्य प्रकरणस्य तत्र अष्टाध्यायीक्रमं पुरस्कृत्य च द्वितीयः अध्यायः आरब्धः भवति। तत्र द्वितीयस्य अध्यायस्य अयं प्रथमः पाठः अस्माकं क्रमे अधुना तत्र आरब्धः भवति। तत्र द्वितीयोऽध्यायः इत्युच्यते। ततः सूत्रं पठ्यते। साक्षात् द्वितीयस्य अध्यायस्य तृतीये पादे प्रविश्य सूत्रम् उद्धरन्नस्ति ग्रन्थकारः। भवद्भिः अवलोक्यमानं स्यादेव यत् द्वितीयस्य प्रथमे पादे द्वितीये पादे तादृशं सूत्रं किञ्चन न लक्षितं स्यात् ग्रन्थकारेण वेदसम्बद्धं यत् प्रकृते नोल्लिखितम्। अतः एव सः साक्षात् तृतीयपादं प्रति गतवान्। तृतीये अपि पादे तृतीयम् इदं सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते। तत्र व्याख्याता इङ्गितं करोति तृतीया इत्येतावद् उक्त्वा। तत्र सूत्रं समग्रम् इत्थं भवति। तृतीया च होश्छन्दसि इति विभक्तिप्रकरणस्थं सूत्रं। तत्रत्या अष्टाध्यायी यदि अस्मत् पुरतः भवति तर्हि सरलता सौकर्यं च भवति सूत्रस्य अर्थस्य अवगमनाय स्पष्टतायै च। सूत्रे जानीमः तृतीया इति प्रथमान्तं पदं वर्तते। प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। होः इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। छन्दसि इति सप्तम्यन्तं भवति। तत्र
अष्टाध्यायी क्रमानुसारं नाम अत्रत्यं स्थलं यदि पश्यामः वयं तर्हि साक्षात् अव्यवहितं प्राक्तनमेव सूत्रं प्रकृते भवति कर्मणि द्वितीया इति। अतः तत्रैव कथयति अयं ग्रन्थकारः, नाम व्याख्याता अस्माकं जयकृष्णमहोदयः अस्ति खलु इदानीं सुबोधिनी व्याख्यायाः कर्ता, कथयति कर्मणि द्वितीया इत्यतः कर्मणीति वर्तते। नाम कर्मणि इत्येतस्य पदस्य अनुवर्तनं प्रकृते भवति इत्युच्यते। सम्यक्। अत्र द्वितीयायां प्राप्तायां तृतीया विधीयते इति च कथयति। च शब्दात् सापि भवति, नाम च शब्दात् सापि नाम सा का द्वितीया अपि भवति इति भावः। च शब्दात् यथा तृतीया च होश्च च इति पठितः खलु अत्र, अतः च ग्रहणेन द्वितीयायाः अपि प्रकृते ग्रहणं भवति इति। तदाह व्याख्याता कथयति तदाह कर्मणि इति। मूले सूत्रार्थं यदि पश्यामः, जुहोतेः कर्मणि तृतीया स्यात् द्वितीया च इति। तृतीया अपि भवति द्वितीया अपि भवति, छन्दसि इत्यपि अस्माभिः न विस्मर्तव्यम्, अर्थात् वेदे इति भावः। सम्यक्। ततः आम् यवाग्वेति, नाम मूले उदाहरणं वयं पश्यामः यदि, तर्हि उदाहरणं दृश्यते। यवाग्वा अग्निहोत्रं जुहोति इत्यस्ति। नाम यवागुरूपं यद्धविः तेन होमं यागम् अथवा हवनं करोति इति भावः। सम्यक्। पश्यामः व्याख्याता किं कथयति, अत्र यवागुशब्दात् तृतीया अग्निहोत्रशब्दाच्च द्वितीया इत्यस्ति। एवं खलु, तत् साक्षात् दृश्यमानमेव अस्ति खलु वाक्यं यदा वयं पठन्तः स्मः। अग्रे कथयति अग्निहोत्रशब्दः हविर्वाचकः। अग्निहोत्रशब्दः प्रकृते हविषः वाचकः वर्तते। जुहोतिश्च प्रक्षेपणार्थः। जुहो नाम हु धातुः अत्र यः प्रयुक्तः वर्तते तः प्रक्षेपणार्थकः प्रकृते वर्तते। अर्थं स्पष्टीकृत्य कथयति यवाग्वभिन्नं हविरग्नौ प्रक्षिपति इत्यर्थः। नाम यवाग्वभिन्नं, यवाग्वाः अभिन्नं यद् हविः वर्तते, हविर्द्रव्यम् अथवा हविर्द्रव्यविशेषः यः वर्तते तम् अग्नौ प्रक्षिपति, तस्य अग्नौ प्रक्षेपं करोति इति अर्थः। एवं खलु। नाम यवागुः एव अत्र अग्निहोत्रं वर्तते, नाम हविः वर्तते, तदग्नौ तस्य प्रक्षेपं करोति इति भावः। तदाह यवाग्वाख्यमित्यादि मूले अपि उक्तः खलु अयं विषयः। ततः पूर्वं किं नाम यवाग्वाख्यम् इति मूले या पङ्क्तिः दृश्यते ततः पूर्वं द्वित्राः पङ्क्तयः मूले सन्ति, ताः पश्यामः। ततः पूर्वं किम् उक्तवान्, अग्निहोत्रशब्दः अत्र हविषि वर्तते, तद् व्याख्यात्रापि यदुक्तम्, अथवा मूलम् अनुसृत्यैव व्याख्यात्रापि तदुक्तम्। अग्निहोत्रशब्दः हविर्वाचकः इति यदुक्तम्। अग्रे किं कथयति, नाम अग्निहोत्रशब्दः हविरर्थे भवति इत्यत्र विनिगमकं किम् इति चेत् तत्र उच्यते यस्य अग्निहोत्रम् अधिष्ठितम् अमेध्यम् आपद्येत इत्यादि प्रयोगदर्शनात् इति। नाम एवं रीत्या वेदे अथवा यागसम्बद्धेषु विधानेषु अथवा यागसम्बद्धविधानपरकेषु ग्रन्थेषु इत्थं तत्र अग्निहोत्र इति शब्दस्य प्रयोगः हविषः अर्थे कृतः दृश्यते इति भावः। एवं खलु इति मूले कथनस्य अभिप्रायः। अग्नये हूयते इति व्युत्पत्तेश्च इत्यपि उक्तम्।
अग्निहोत्रं नाम अग्नये हूयते इति तस्य व्युत्पत्तिरुच्यते। अतः अग्नये हूयते यत्तद् हविः भवति। अतः अग्निहोत्रशब्दः तन्नाम्ना अत्र नाम हविषः अर्थे प्रयुक्तः इति अस्माभिः अवगन्तव्यम् इत्यस्ति। ततः कथयति किमुक्तवान् व्याख्याता यवाग्वभिन्नं हविरग्नौ प्रक्षिपति इत्यर्थः। तदाह यवाग्वाक्यमित्यादि मूले द्रष्टव्यं। यवाग्वाक्यं हविः देवतोद्देशेन त्यक्त्वा प्रक्षिपति इत्यर्थः। यवागूः एवं खलु मधुरनिर्मित धान्यमधुरघृतादिभिः निर्मितः खाद्यविशेषः एवं खलु हविर्विशेषः सः यवागुः इति अत्र उच्यमानः वर्तते। भाषान्तरेण अद्यत्वे तद् दलिया, लोकभाषायां दलिया इत्यपि वदन्ति एवं किल। अतः यवाग्वाक्यं हविः देवतोद्देशेन त्यक्त्वा प्रक्षिपति नाम देवतायै त्यक्त्वा नाम तत्र हस्तेन वा अथवा तत्र स्रुवा भवति खलु यागकर्मणि तन्माध्यमेन वा अग्नौ प्रक्षिपति इति अर्थः। तर्हि यवागुः एव अग्निहोत्रम् इति अस्ति खलु। तर्हि अत्र अहं व्याख्यातुः विवरणस्य अथवा व्याख्यात्राग्रे यदुच्यमानं वर्तते तस्य कथनस्य तस्य पठनात् प्रागेव तत्र एकः विषयः उच्यते। मूले उक्तं खलु नाम तृतीया भवति इति। तर्हि यवागुः या वर्तते सा अग्निहोत्रम् अस्ति। अग्निहोत्रं च यद् वर्तते तत् यवागुः अस्ति। तर्हि उभयोः अभेदः खलु। अभेदत्वात् तर्हि कथं यवाग्वा अग्निहोत्रं जुहोति इति उक्तम् एवं खलु। विशेष्यविशेषणभावः यदि प्रकृते वर्तते तर्हि यवाग्वा अग्निहोत्रेण जुहोति इति खलु वक्तव्यं। यवाग्वा अग्निहोत्रम् एकत्र तृतीया एकत्र तत्र द्वितीया कथमेवं सङ्गतिः। द्वितीया चेत् उभयत्र द्वितीया स्यात्। यवागुम् अग्निहोत्रं जुहोति यतः सूत्रेण द्वितीयापि विधीयते तृतीयापि विधीयते। यवाग्वा अग्निहोत्रं जुहोति इति चेत् इति कथम् एवं खलु। अतः एवं रीत्या विशेष्यविशेषणयोः विभक्तिव्यत्यासः अयं छान्दसः इति वक्तव्यम् इति अहं चिन्तयामि। सम्यक् पश्यामः अग्रे व्याख्याता किं कथयति इति एकवारं तं पठामः। कथयति भिन्नविभक्त्यवरुद्धत्वे अपि नाम विभिन्नायाः विभक्तेः अवरुद्धत्वं भवति। भिन्नार्थकविभक्त्यान् अनवरुद्धत्वात् नाम भिन्नार्थकविभक्तिः या वर्तते तस्याः तु अवरोधः न भवति, अनवरोधत्वं भवति। भिन्नविभक्तित्वं भिन्नः विषयः, भिन्नार्थविभक्तित्वम् इति कश्चन भिन्नः विषयः भवति। कथयति अनवरुद्धत्वात् नामार्थयोरभेदान्वयः नाम प्रकृते नामार्थयोः कश्चन अभेदेन अन्वयः वर्तते इति। भाष्ये चैतत् सूत्रं प्रत्याख्यातं नाम नामार्थयोः अभेदः नाम प्रकृते यवागुः या वर्तते सैव अग्निहोत्रं वर्तते। अग्निहोत्रं किं वर्तते? अग्निहोत्रं यवागुः वर्तते इति कृत्वा प्रकृते ये शब्दाः प्रयुक्ताः वर्तन्ते तच्छब्दद्वारा यः अर्थः उच्यमानः वर्तते तयोः अभेदः वर्तते। नाम प्रकृते परस्परं विशेष्यविशेषणभावः अस्ति। तथापि उक्ते उदाहरणे विभक्तिभेदः यः दृश्यमानः अस्ति तादृशः प्रयोगः यदि क्वापि छन्दसि कृतः वर्तते तर्हि विशेष्यविशेषणत्वे सति विभक्तिभेदः छान्दसः चिन्तनीयः इति मम भाति। अन्यथा उदाहरणं विशेष्यविशेषणभावः चेत् उभयत्रापि तृतीया स्यात् अथवा उभयत्रापि द्वितीयैव स्यात् इति भाति किल। अस्तु अग्रे किं कथयति? अग्निहोत्रशब्दः हि अग्नावपि वर्तते। यस्य अग्निहोत्रं प्रज्वलितम् इति दर्शनात् नाम अग्निहोत्रशब्दः अग्न्यर्थे अपि प्रयुज्यते। हूयते अस्मिन्निति व्युत्पत्तेश्च तत्तु मूलेपि उक्तम् अग्निहोत्रशब्दः अत्र हविषि वर्तते। ततः तद्यदा यवागुशब्दात् तृतीया अग्निहोत्रशब्दः हि अग्नौ वर्तते जुहोतिश्च प्रीणने
एवं खलु? यवाग्वा अग्निं प्रीणयति इत्यर्थः। एवमपि प्रकारान्तरेणापि नाम अग्निहोत्रशब्दस्य अर्थान्तरं स्वीकृत्यापि समन्वयनं कृतं वर्तते, अग्न्यर्थं स्वीकृत्यापि। कथयति यदा यवागुशब्दात् द्वितीया तदा अग्निहोत्रशब्दः हविषि वर्तते जुहोतिश्च प्रक्षेपणे। यवाग्वाख्यं हविर्द्रव्यं प्रक्षिपतीत्यर्थः। कदा? अग्निहोत्रशब्दः यदा हविरर्थे भवति तदा। सम्यक्। अतः विभक्तिभेदपरकः यः संशयः अधुनैव जातः, तथा चेत् अग्निहोत्रं तर्हि अग्न्यर्थे स्वीकर्तव्यः स्यात् अग्निहोत्रशब्दः इति मम भाति। भवन्तः सुधीयः श्रोतारः इतोपि अत्र सूक्ष्मतया चिन्तनं कर्तुं पारयन्ति। विभक्तिभेदस्य यद्यपि व्याख्यात्र स्पष्टतया समन्वयनं प्रदत्तं वर्तते, अतः मया यत् पूर्वमुक्तं किं यत् विशेषविशेषणत्वे सत्यपि विभक्तिभेदः छान्दसः तादृशव्याख्यानापेक्षया व्याख्यात्रा उक्तं यद्व्याख्यानं तस्य व्याख्यानस्य प्रकृते साधुता प्राबल्यं च भाति इति अहं चिन्तयामि। इतोपि विस्तरार्थं तु उदग्रन्थः द्रष्टव्यः भवेत्। एवं किल? नागेशस्तु तत्र एतावदेव कथयति। हूयते तत् होत्रं ततः अग्निपदेन षष्ठी तत्पुरुषः अग्नये हूयते इति त्वर्थप्रदर्शनं यवाग्वा इति वाक्ये जुहोतिस्त्यागपूर्वके प्रक्षेपे वर्तते। एतावदेव सः उक्तवान् अस्ति। एतद् मोर्तीलाल् बनारसीदास् इति पुस्तकं यद् वर्तते तस्य इदानीम् अग्रे भवन्तः जानन्ति एव, बालमनोरमा अपि नास्ति, तत्त्वबोधिनी अपि नास्ति, परन्तु सुबोधिनी व्याख्या वर्तते, अपि च अधः शेखरव्याख्या वर्तते। एतद् व्याख्या द्वयं पुरस्कृत्य वयम् अत्र पठन्तः स्मः। अस्तु, ततः अस्मिन् सूत्रे तावत् एतावानेव विशेषः भवति। अधुना वयम् अग्रिमं सूत्रम् अत्र पठामः। तत्र अग्रे भवति सूत्रं, व्याख्याता अपि तत्र इङ्गितं करोति, द्वितीया इत्येतावत् उक्त्वा। मूलं पश्यामश्चेत् सूत्रं दृश्यते, द्वितीया ब्राह्मणे इत्यस्ति। द्वितीया इति प्रथमाविभक्तेः एकवचनं भवति। ब्राह्मणे इति च सप्तमीविभक्तेः एकवचनं भवति। तत्र सूत्रम् इदमपि विभक्तिप्रकरणस्थमेव भवति। व्याख्याता कथयति दिवस्तदर्थस्य इति वर्तते, अर्थात् तस्य सूत्रस्य अत्र अनुवर्तनं भवति। सम्यक्। अपि च अधिकर्थतयेषां कर्मणि इत्यतः कर्मणि इत्येतस्यापि अनुवर्तनं विज्ञेयम्। सम्यक्। अन्यथा कर्मणि इति अर्थः न लभ्यते। भवतु, व्याख्याता कथयति तदाह ब्राह्मणेत्यादि सूत्रार्थः मूले द्रष्टव्यः। ब्राह्मणविषये प्रयोगे दिवस्तदर्थस्य कर्मणि द्वितीया स्यात्। दिवस्तदर्थस्य इति च सूत्रमस्माभिः पूर्वं सुष्ठुतया पठितमेव अस्ति। अतः पठितात् सूत्रात् तदर्थस्य दिवस्तदर्थस्य इत्येतस्य पदस्य अथवा इत्येतनयोः इति एतयोः पदयोः अर्थस्पष्टता पुनः वक्तव्या इति नास्ति, विषयः अयं स्फुट एव। समीचीनं। तदाह ब्राह्मणेत्यादि। अस्तु, सूत्रार्थः पठितः खलु। ब्राह्मणविषये प्रयोगे दिवस्तदर्थस्य कर्मणि द्वितीया स्यात्। व्याख्याता कथयति सोपसर्गस्य छन्दसि विभाषोपसर्गे व्यवस्थितविभाषयापि सिद्धे निरुपसर्गार्थ आरम्भः। विभाषोपसर्गे इति पठ्यते खलु। अतः प्रकृते
विभाषोपसर्गे इत्यनेन एव सिद्धे कुतः अयं सूत्रारम्भः इति चेत् निरुपसर्गार्थ आरम्भः, अयम् आरम्भः निरुपसर्गार्थः वर्तते इति। षष्ठ्यपवादः मूले उक्तं खलु, षष्ठ्याः अपवादः वर्तते दिवस्तदर्थस्य इति प्राप्तायाः, नाम व्याख्याता जिज्ञासाम् उपशमयति। नाम केन सूत्रेण विहितायाः षष्ठ्याः अयम् अपवादः भवति इति चेत् दिवस्तदर्थस्य इत्यनेन सूत्रेण या षष्ठी विधीयते तस्याः षष्ठ्याः अयम् अपवादः भवति इति। समीचीनम्। इतः अग्रे व्याख्यात्रा तत्र चर्चा न कृता वर्तते, नाम उदाहरणस्य चर्चा न कृता वर्तते। उदाहरणं वयं स्वयं पश्यामः, मूलं पश्यामश्चेत् तत्र उदाहरणं दृश्यते। गाम् अस्य तदहः सभायां दीव्येयुः इत्यस्ति। अपि च ब्राह्मणशब्दात् अत्र किं ग्राह्यम् इत्यस्ति विषयः इति चेत् वेदव्याख्यानपरकाः ग्रन्थाः भवन्ति खलु, ब्राह्मणग्रन्थाः, एवमेव आरण्यकग्रन्थाः अथवा वेदाङ्गानि यानि भवन्ति खलु, एवं रीत्या तेषु एव ब्राह्मणग्रन्थाः अपि भवन्ति। अतः ते ब्राह्मणग्रन्थाः प्रकृते ब्राह्मणशब्देन ग्राह्याः। तत्र दिवस्तदर्थस्य यत्कर्म वर्तते, नाम दिवधातोः यत्कर्म भवति तस्मिन् कर्मणि द्वितीया विभक्तिः भवति इति अर्थः अत्र द्रष्टव्यः। तत्र च कर्मणि षष्ठी दिवस्तदर्थस्य इत्यनेन या प्राप्ता भवति तस्याः बाधः अत्र क्रियते। एवं खलु। तर्हि प्रकृते उदाह्रियते गाम् अस्य तदहः सभायां दीव्येयुः इति। नाम या गौः वर्तते तस्याः गोः सभायां क्वचित् मिथः दानादानं कुर्युः इति सामान्येन अत्र अर्थः अवगन्तुं शक्यः। प्रकृते दिवधातुः प्रयुक्तः वर्तते इति साक्षात् अस्माभिः दृश्यते, द्रष्टुं शक्यते। विधिलिङि प्रथमपुरुषस्य बहुवचनत्वेन दीव्येयुः इति प्रयोगः कृतः वर्तते। अस्याः देवनक्रियायाः कर्म भवति गोशब्दः। अतः तस्मिन् कर्मणि प्रकृते षष्ठी प्राप्ता, परन्तु प्रकृतसूत्रेण तत्र षष्ठी नाम द्वितीयायाः विधानं कृतम् इति कृत्वा गाम् अस्य तदहः सभायां दीव्येयुः इति गाम् इति द्वितीया विभक्तिः प्रकृते कृता। यद्यपि दिवस्तदर्थस्य इत्येतस्य यदि प्रवृत्तिः स्यात् तर्हि तु विकल्पेन, नाम षष्ठी अपि भवति स्म द्वितीया अपि भवति स्म, परन्तु प्रकृते षष्ठ्याः तु सर्वात्मना निवृत्तिरेव अपेक्षिता इति कृत्वा दिवस्तदर्थस्य इत्यनेन प्राप्तायाः षष्ठ्याः अपवादभूतैव एषा द्वितीया इति कृत्वा तत्र गाम् इति एवं रीत्या गोशब्दे द्वितीया विभक्तिः एव व्यवह्रियते इति द्वितीया ब्राह्मणे इत्येतस्य सूत्रस्य अभिप्रायो भवति। अतः ब्राह्मणग्रन्थे यत्र यत्र दिवधातोः प्रसङ्गः वर्तते तत्र तद्वियोगे कर्मणि विभक्तिविवेकः यदि कर्तव्यः तर्हि द्वितीया ब्राह्मणे इति पाणिनेः अनुशासनमिदम् अस्माभिः स्मर्तव्यं भवति इति एतावान् विशेषः द्वितीया ब्राह्मणे इति सूत्रे भवति। अधुना वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं कुतः उद्ध्रियमाणं वर्तते ग्रन्थकारेण इति पश्यामः। अस्तु, तत्र व्याख्याता इङ्गितं करोति चतुर्थ्यर्थे। मूले सूत्रं पश्यामश्चेत् तद् विभक्तिप्रकरणस्थमेव वर्तते। चतुर्थ्यर्थे बहुलं छन्दसि इति दृश्यते सूत्रम्। सूत्रस्य पदविभागं कुर्मः।
चतुर्थ्यर्थे इति सप्तम्यन्तं भवति, बहुलम् इति प्रथमान्तं भवति, छन्दसि इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। चतुर्थ्यर्थे अत्र विग्रहः इत्थं कर्तुं शक्यः। चतुर्थ्याः अर्थः चतुर्थ्यर्थः तस्मिन् चतुर्थ्यर्थे। बहून् अर्थान् लात् इति बहुलम् उपपदसमासः भवति। बहुलं च अस्माकं सुपरिचितमेव, क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद् विभाषा क्वचिदन्यदेव। विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इत्युच्यते। अस्तु, नाम तदेव बहुलशब्दः यत्र यत्र आगतः एतावता अस्माकं सविधे तत्र तत्र सर्वत्रापि अस्माभिः विचारः कृतः एव खलु, तद्वत् प्रकृतेऽपि कार्यः इति। एवं खलु। किं किं प्रकृते अनुवर्तते इति द्रष्टव्यं भविष्यति यदि सूत्रस्य अर्थः स्फुटः ज्ञेयः इति चेत्। षष्ठी शेषे इत्येतस्मात् सूत्रात् प्रकृते षष्ठी इति एतस्य पदस्य अनुवर्तनं भवति। समीचीनं। मूले सूत्रार्थं यदि पश्यामः तर्हि तत्र तु उक्तं षष्ठी स्यात्, तावदेव एतावदेव उक्तमस्ति। परन्तु छन्दसः अयं विषयः वर्तते इति कृत्वा छन्दसि विषये गम्यमाने चतुर्थ्यर्थे षष्ठीविभक्तिः भवति, परन्तु बहुलं भवति, बहुलत्वं पुरस्कृत्य भवति इति भावः। अतः तत्र अयं पूर्णतया सूत्रार्थः ज्ञेयः। चतुर्थ्यर्थाः च के भवन्ति इति अस्माभिः सविस्तरं कारकप्रपञ्चे ज्ञातं वर्तते। समीचीनं। ततः अग्रे कथयति, व्याख्याता किं कथयति इति पश्यामः। बहुलग्रहणात् चन्द्रमसे रुदमीरात्र्यै इत्यादौ षष्ठ्यभावः। अत्र पाठः कश्चन नष्टः अस्ति वा इति भाति। बालमनोरमायाम् एषः पाठः द्रष्टव्यः। अस्तु, नाम बहुलग्रहणात् चन्द्रमसेः उदमी इति उक्तवान्। उदमी रात्रि, उदमी इति स्यात्, परन्तु विवक्षा का व्याख्यातुः इति न ज्ञायते। इत्यादौ षष्ठ्यभावः, नाम इत्यादिषु प्रयोगेषु षष्ठेः अभावः इति कथयन्नस्ति। नाम कश्चन प्रयोगः तर्हि अयं स्यादिति भाति, वैदिकः प्रयोगः। अस्तु, तर्हि उदाहरणं पश्यामः। मूले अस्ति पुरुषमृगश्चन्द्रमसः। पुरुषमृगः चन्द्रमसः इत्यस्ति। नाम चन्द्रमाः यः वर्तते तस्मै अयं पुरुषः वर्तते। अयं पुरुषः चन्द्रमसः कृते वर्तते इति वस्तुतः तत्र चतुर्थ्यर्थः वर्तते। तथापि सति चतुर्थ्यर्थे अपि प्रकृते चतुर्थी न भवति, परन्तु षष्ठी भवति। अर्थस्तु स एव भवति, अर्थस्तु चतुर्थ्याः एव भवति, परन्तु षष्ठी अत्र व्यवह्रियते। अतः प्रकृते चन्द्रमसः, चन्द्रमस् इति शब्दस्य षष्ठीविभक्तेः एकवचनं चन्द्रमसः इति प्रयुज्यते इति भावः। सम्यक्। इति एकम् उदाहरणम्। अग्रिमम् उदाहरणं पश्यामः। गोधाकालका दार्वाघाटस्ते वनस्पतीनाम् इत्युच्यते। सम्यक्। तत्र गोधा प्राणिविशेषः भवति, कालका इति पक्षिविशेषः भवति, दार्वाघाटः इत्यपि पक्षिविशेषः भवति। दार्वाघाटः यस्य तत् तीक्ष्णः चञ्चुः भवति अग्रे, तेन
तत्र वृक्षे ताडं ताडं छिद्रमेव करोति, बृहत् छिद्रं करोति, स्वस्मै छिद्रात्मकमेव गृहं करोति। अतः तत्र गोधा कालका दार्वा घाटः ते वनस्पतीनाम् इति खलु चेत् अत्र गोधा इति पृथक् कर्तव्यं, कालका वस्तुतः पृथक् अस्ति, दार्वा घाटः इति च पृथक् वक्तव्यम्, एवं खलु। ते वनस्पतीनां, ते ये गोधा कालका धार्वा घाटादयः वर्तन्ते ते वनस्पतीनां वर्तन्ते। वनस्पतीनाम् इति को अर्थः? वनस्पतिभ्यः इमे वर्तन्ते इति भावः। अतएव तत्र उक्तं किम् अग्रे, वनस्पतिभ्यः इत्यर्थः इति, एवं खलु। वनस्पतिः इत्यनेन वनदेवताः अपि गृहीतुं शक्यन्ते, अथवा सस्यानि वृक्षादीनि सस्यानि अथवा वृक्षादयः अपि अत्र वनस्पतिशब्दद्वारा गृहीतुं शक्यन्ते। अतः प्रकृते वस्तुतः वनस्पतिभ्यः इति तादर्थ्यचतुर्थी भवति, तादर्थ्यचतुर्थी अत्र प्राप्ता भवति, परन्तु तादर्थ्यचतुर्थीं प्रबाध्य प्रकृते प्रकृतसूत्रेण षष्ठी विभक्तिः विधीयते। इत्थं वाक्यम् इदं तत्र ब्राह्मणग्रन्थेषु दृश्यते। तत्र वस्तुतः अर्थः चतुर्थ्याः, परन्तु श्रूयते षष्ठी इति सूक्ष्मेक्षिकया अस्माकं सूत्रकारमहोदयेन दृष्टम् इति कृत्वा तस्य विवेचनं प्रकृते कृतं। सम्यक्। ततः आम्, अत्र वार्तिकमेकं पठ्यमानं वर्तते। तद्वार्तिकविषये व्याख्यात्रा किमपि उक्तं न दृश्यते, परन्तु वयं पठामः। तत्र षष्ठ्यर्थे चतुर्थी इति वाच्यम् इत्यस्ति। सूत्रेण किमुक्तं? चतुर्थ्यर्थे बहुलं छन्दसि का षष्ठी भवति, षष्ठ्यर्थे चतुर्थी, षष्ठ्यर्थे चतुर्थी भवति इति वक्तव्यं। नाम षष्ठ्यर्थे चतुर्थी अपि क्वचित् दृश्यते इति भावः। तर्हि किम् उदाहरणं तत्र इति चेत् या खर्वेण पिबति तस्यै खर्वः इत्युच्यते, एवं खलु। वस्तुतः प्रकृते या खर्वेण पिबति तस्य खर्वः अस्ति, क्षन्तव्यं, तस्याः इति स्त्रीलिङ्गेन एव वक्तव्यं, तस्याः अयं खर्वः वर्तते इति वस्तुतः वक्तव्यं। परन्तु प्रकृते षष्ठ्यर्थः वर्तते, षष्ठ्यर्थः यः कोऽपि सम्बन्धादिः अत्र पुरस्कृत्य षष्ठ्यर्थः वक्तुं शक्यः, परन्तु षष्ठ्यर्थे प्रकृते चतुर्थी विभक्तिः अनेन वार्तिकेन विधीयते इति कृत्वा तस्यै इति, तस्य नाम प्रकृते तस्याः इति न, तस्यै इति चतुर्थी एव प्रकृते भवति इति भावः। सम्यक् इति अस्ति अत्र कश्चन विशेषः। सम्यक्। एवं च सूत्रे अत्र वार्तिकमपि एकम् अस्माभिः पठितम्। ततः अग्रे अग्रिमं सूत्रम् अधुना पठनीयं। व्याख्याता तत्र इङ्गितं करोति यजेः। मूले पश्यामश्चेत् सूत्रमस्ति यजेश्च करणे इति। सूत्रस्यास्य पदच्छेदं पश्यामः। तत्र यजेः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनं भवति। करणे इति सप्तम्यन्तं भवति। तत्र साक्षात् अव्यवहितमेव अग्रिमं सूत्रं वर्तते। अतः चतुर्थ्यर्थे बहुलं छन्दसि इत्यस्मात् सूत्रात् बहुलं छन्दसि इत्यनयोः द्वयोः पदयोः अनुवर्तनं भवति। यद्यपि बहुलफलं तु गतसूत्रे तथा नोक्तम्, उदाहरणानि द्रष्टव्यानि, परन्तु कदाचित् अग्रे उच्येत, द्रक्ष्यामः। एवं खलु। ततः
आम् यजेः इति षष्ठ्यन्तं च इति अव्ययं करणे इति सप्तम्यन्तमित्युक्तमेव बहुलं छन्दसि अनयोः पदयोः अनुवर्तनं भवति षष्ठीशेषे इत्यस्यापि अनुवर्तनं प्रकृते भवति सम्यक् एवम् अनुवृत्तिं विज्ञाय ततः सूत्रार्थं पश्यामः परन्तु ततः पूर्वं व्याख्याता किं कथयन्नस्ति इत्यपि पश्यामः व्याख्याता कथयति यजेर्धातोः करणे कारके छन्दसि विषये बहुलं षष्ठी स्यात् इति मूले तु किमुक्तम् इह छन्दसि बहुलं षष्ठी तावदेव नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते एवं किल सा च शैली ग्रन्थकर्तुः अस्माकं न नूतन आरम्भादेव पठन्तः स्मः यत् शेषपूर्णेन एषः सूत्रार्थं व्याचष्टे आम् तर्हि बहुलम् इति कथयति खलु नाम मूले उक्तं खलु बहुलं छन्दसि नैव एतत्तु बहुलं छन्दसि इत्यत्र यत् बहुलम् इति पदं प्रयुक्तं तत्तु अग्रिमसूत्रस्य विषये उच्यमानमस्ति कुतः यथा किं कथयति अदो जग्धिः इत्यतः अद इति तत्रत्यः तु अयं प्रसङ्गः एव नास्ति अयं प्रसङ्गः अत्रैव नाम चतुर्थ्यर्थे बहुलं छन्दसि इत्यतः साक्षात् अव्यवहिततया परतः वर्तते यत् सूत्रं यजेश्च करणे तत्र तु बहुलम् इत्यस्य अनुवर्तनं गतसूत्रादेव साक्षात् ततः एवं खलु तर्हि उदाहरणं पश्यामः घृतस्य घृतेन वा यजते एवं किल करणे कारके एषा षष्ठी वर्तते अतः घृतस्य यजते कोऽर्थः नाम घृतेन यजते इत्यर्थः तर्हि तत्र तृतीया अपि भवत्येव करणे तृतीया अपि भवति अतः घृतस्य यजते इत्यपि घृतेन यजते इत्यपि घृतस्य घृतेन वा यजते इति उभयथापि प्रयोगः अत्र द्रष्टव्यः सम्यक् एवमेव वयं करणरूपम् अन्यदपि स्वीकर्तुं शक्नुमः अथवा द्रष्टुं शक्नुमः यत् तत्र छन्दसि व्यवहृतं भवति अथवा प्रयोगं दृष्ट्वा तस्य व्यवहारः कर्तुं शक्यः समीचीनम् अस्तु इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः अधुना ग्रन्थकारः चतुर्थं पादं प्रविष्टः तृतीये पादे नाम द्वितीयाध्यायस्य तृतीये पादे यावान् विशेषः वैदिकः उक्तः आसीत् सः उपसंहृतः नाम सम्पन्नः अधुना चतुर्थस्य पादस्य सूत्रं वर्तते अग्रे बहुलं व्याख्याता इङ्गितं करोति बहुलं मूलं पश्यामश्चेत् बहुलं छन्दसि इति तावदेव वर्तते बहुलम् इति प्रथमान्तम् इति वयं जानीमः छन्दसि इति सप्तम्यन्तं छन्दस् इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं वर्तते इति च तत्र दृश्यते ततः प्रकृते किं किम् अनुवर्तते इति व्याख्याता स्वयमेव वदन्नस्ति किं कथयति अदो जग्धिः अर्थात् अदो जग्धिर्ल्यप्तिकिति इत्यतः अद इति लुङ्सनोर्घस्ल् इत्यतः घस्ल् इति च एवं खलु इति अनुवर्तते अतः सूत्रार्थं वयं मूले पश्यामः यदि अदो घस्लादेशः स्यात् व्याख्यात्रापि उक्तं किम् अदो बहुलं घस्लादेशः बहुलं घस्लादेशः प्रवर्तते अत्र इति भावः नैव व्याख्यातु वस्तुतः तत्र मम सविधे यत् पुस्तकं वर्तते तत्र पूर्णविरामः वारणीयः व्याख्यायां सः दोषवशात् लग्नः वर्तते तत्र अतः पूर्णविरामम् अपसार्य तत्र एकं वाक्यं समग्रं पठामः चेत् अदो बहुलं घस्लादेशः स्यात् छन्दसि इति उच्यते एवं खलु इत्यस्ति आम् तर्हि उदाहरणं पश्यामः घस्तामिति इत्यस्ति अग्रे तत्र मूले पश्यामश्चेत् घस्तां नूनम् एवं खलु किञ्चित् मम पुस्तके लेखने ईश तत्र दोषः जातः अस्ति घस्तामनूनम् इति
पश्चात् केनापि योजितमस्ति। वस्तुतः घस्ताम् अनूनम् इति नास्ति, घस्तान् नूनं, घस्तां नाम तत् स्पष्टप्रतिपत्त्यर्थं वयं हलन्तरूपं मु इति वर्णं योजयितुं शक्नुमः। नाम तामादेशद्वारा लब्धः ताम् इति अस्ति सः घस्ताम् इति, परन्तु अग्रे स्वरः नास्ति इति कृत्वा अनुस्वारेणैव भाव्यं वस्तुतः घस्तान् नूनम् इत्येव भवेत्। समीचीनं। तत्र वस्तुतः इदम् अद भक्षण इति धातुः भवति खलु, तस्य लुङि प्रथमपुरुषस्य द्विवचने इदं रूपं भवति। तदेव व्याख्याता अपि कथयन्नस्ति अदेर्लुङि रूपम् इति कथयति। कथं रूपसिद्धिः अदधातुः भवति, तस्मात् लुङ् भवति, तस् इति विकरणप्रत्ययः भवति। शपं प्रबाध्य चिलिलुङ् इत्यतः चिलिप्रत्ययः, अपि च एवं ततः प्रकृते नाम अग्रे वक्ष्यते सूत्रं किं मन्त्रे घसः वर्णशब्दहात् वृचिगृगमिजनिभ्यो लेः इत्यनेन च्लेः अर्थात् लेः, लेः अर्थात् च्लेः इति, अर्थात् लेः लुक् भवति इति। तत्र चकारं त्यक्त्वा लि इत्येव गृहीतः वर्तते सूत्रकारेण। तत्सर्वम् अग्रे पठिष्यते अस्माभिः विस्तरेण। अतः तेन प्रकृते लेर् लुक् भवति, नाम चिलेः लुगेव भवति, अद् तस् इति अवशिष्यते। ततः च प्रकृतसूत्रं यत् पठितम् अस्माभिः बहुलं छन्दसि एतेन घस्लादेशः, स च आदेशः लिदित् भवति इत्यपि वयं जानीमः। अतः घस् तस् इत्यवस्थायां तत्र नाम व्याख्याता कथयिष्यति अग्रे अडभाव इति, परन्तु ततः अपि पूर्वं मूलं यदि पश्यामः वयं लुङि मन्त्रे घस इति च्लेर् लुक् वक्ष्यते अग्रे, अतः एव सङ्ख्यां प्रदर्शितवान् अस्ति 3402 इति, नाम कौमुदी सङ्ख्या सा। नाम एतेन वक्ष्यमाणेन च्लेः लुक् भवति। अडभावः, अडभावः कथं तद् वदति बहुलं छन्दसि नमाङ्योगे इत्यनेन अड नाम लुङ् अस्ति चेदपि अडभावः अत्र वेदविषये न भवति इति भावः। अतः घस् तस् इत्यवस्थायां तस्थस्थमिपान्तान्तं तामः इत्यनेन सूत्रेण तामादेशः, घस्ताम् इति च तत्र आदेशः भवति। घस्तां नूनम् इति, नूनम् एताभ्यां नाम नूनम् एतौ भुक्तवन्तौ इति अर्थः। तर्हि पश्यन्तु, एषा वैदिकी व्यवस्था यदि न ज्ञायेत तर्हि कथं वेदे घस्ताम् इति दृष्ट्वा वयं एषः कीदृशः प्रयोगः अस्ति इति ज्ञातुमेव न शक्नुमः। तेन वेदार्थः एव कर्तुं न शक्यते। अतः नूनं कौमुदीक्रमेण ये पठन्तः सन्ति भवन्तः, ते उत्तरकृदन्तं समाप्य कौमुदी समाप्ता इति यद्यपि ग्रन्थकारः लिखति, परन्तु भवन्तः तत्र पूर्णविरामं मा कुर्वन्तु। व्याकरणस्य मुख्यम् उद्देश्यं यद् वर्तते, यत् वेदरक्षा भवतु, वेदार्थः ज्ञातः भवतु, तदर्थं यथा एतावत् पर्यन्तं भवन्तः श्रमं कृतवन्तः तद्वद् अग्रे अपि वैदिकीं प्रक्रियां स्वरप्रकरणान्तां समग्रां कौमुदीं भवन्तः च पठेयुः इति अहं विनिवेदयामि। अस्तु, अग्रे किं कथयति पश्यामः। व्याख्याता नाम मूले यद् उदाहरणान्तरम् अस्य सूत्रस्य उक्तं वर्तते किल, बहुलं छन्दसि इत्येतस्य, तद् उदाहरणान्तरोपस्थापनं कुतः इति तदङ्गत्वेन आदौ एकं वाक्यं कथयति। तद् अवश्यं श्रोतव्यं। किं कथयति? नन्विदं लुङ्सनोः इत्यनेन सिद्धम् इत्याशङ्क्य उदाहरणान्तरमाह। लुङ्सनोर्घस्लु इति खलु सूत्रं पठितमस्माभिः। तेनैव खलु सिद्धम्। अतः नाम तेनैव घस्तां नूनम् इत्यत्र घस्ताम् इत्यत्र घसादेशः अधः स्थाने भवितुमर्हति खलु। अतः अस्य सूत्रस्य उदाहरणत्वेन इदं कुतः प्रदेयं? यद्यपि छन्दसि व्यवहृतं सत्यम् अङ्गीकुर्मः, तथापि अन्यद् यत् सूत्रं वर्तते येन लौकिकेष्वपि उदाहरणेषु घस्लादेशः कृतः, तेनैव वेदेपि सिद्ध्यति एव खलु। यतः लोकसंस्कृताय उक्तानि सूत्राणि वेदे न प्रयुज्यन्ते इति नास्ति खलु। तैः वेदेपि व्यवस्था क्रियते, परन्तु विशिष्य वैदिकी या व्यवस्था अस्ति सा तु व्यवस्था लोके न भवति
एवं खलु। अतः किमुक्तवान् इत्यनेन सिद्धम् इति आशङ्क्य उदाहरणान्तरमाह। अतः अन्यदुदाहरणं प्रकृते कथयति। तदुदाहरणान्तरं किमिति चेत् तत्र कथयति सग्धिरिति इति, एवं खलु। सग्धिश्च मे इति आगच्छति खलु तत्र यजुर्वेदे, तदुच्यमानं वर्तते सग्धिरिति। अतः तस्य क्रमशः तत्र प्रक्रियां व्याख्याता अस्मत् सारल्याय कथयन् अस्ति। प्रकृते च अस्य घस्लादेशस्य प्रयोजनं वस्तुतः वर्तते। गत उदाहरणे तु प्रकारान्तरेणापि सिद्धिः शक्या, क्लेशो नास्ति, परन्तु प्रकृते विशिष्य तत्र प्रयोजनं वर्तते एव। आम्, तत्र आदौ कथयति ग्धिः भक्षणं नैव अदनं ग्धिः इति कथयति। ग्धिः नाम अदनम् इति कथयति। तर्हि तत्र कथयति अदेः क्तिनि नाम अद् भक्षणे इति यः धातुः, अदादिगणस्य प्रथम एव धातुः पूर्वं पठितः अस्माभिः, अदेः क्तिनि घस्लादेश नाम क्तिन् प्रत्ययः परतः भवति, तस्य अदधातोः घस्लादेशः क्रियते, का स्थितिः जायते। अपि च अयं घस्लादेशः केन, यत् प्रकृते सूत्रं पठ्यमानमस्ति अस्माभिः बहुलं छन्दसि इत्यनेन, का स्थितिः जाता, घस् ति। सम्यक्। अग्रे कथयति पश्यन्तु, घसि भसोर्हलि च इत्युपधा लोपे। सम्यक्। तर्हि तत्र उपधाभूत नाम घस् इति आदेशे उपधावर्णः अस्ति, अकारः खलु घकारात् परतः विद्यमानः, तस्य लोपः भवति। का स्थितिः जाता, घस् ति। सम्यक्। ततः कथयति व्याख्याता झलो झलि इति सलोपः। सम्यक्। नाम ति इत्येतस्य तकारात् पूर्वं यः वर्तते सकारः, तस्य लोपः भवति, घ ति। सम्यक्। ततः कथयति झषस्तथोर्धोधः इति धत्वं घ धि इति जातं, घस्य जष्ट्वम्, एवं खलु। जष्ट्वात् घकारस्य तर्हि गकारः आगच्छति, ग्धि ग्धि इति जायते। एवं रूपसिद्धिः जाता। इदानीम् अत्र कांश्चन विषयान् व्याख्याता इतोपि विचारयन् अस्ति। पश्यन्तु, रुचिकरः विचाराः सन्ति, एतत् सम्बद्धाः अन्ये विचाराः सर्वेपि अस्माभिः पूर्वं पठिताः वर्तन्ते इति कृत्वा अहं चिन्तयामि भवन्तः नूनमेव अग्रे व्याख्यात्रा उच्यमानान् विचारान् अवगन्तुं पारयेयुः। किं कथयति पश्यन्तु, जष्ट्वं कृतं खलु घ धि इत्यवस्थायां। कथयति न च जष्ट्वे कर्तव्ये अल्लोपस्य स्थानिवत्वम्। एवं खलु। केन? एतदस्ति खलु अस्माकम् अचः परस्मिन् पूर्वविधौ, एवं खलु। कुतः स्थानिवद्भावः नाम अल्लोपः यदि अकारत्वेन तत्र उपस्थितः स्थानिवद्भावं प्राप्य, तर्हि झलां झष् झषि इत्यनेन झषपरकत्वाभावात् जष्ट्वं न खलु स्यात् इत्याशङ्क्यते। परन्तु तस्य नाम उपचारः नाम समाधानमुच्यते। किं? न पदान्त इति सूत्रेण जष्ट्वे तन्निषेधात्। न पदान्तद्विर्वचनवरेयलोपस्वर सवर्णानुस्वार दीर्घजस् इति जश्चर विधिषु उच्यते खलु, जस् इति अस्ति। अतः जष्ट्वे अयम् अल्लोपः स्थानिवद्भावं न प्राप्नोति इति कृत्वा जष्ट्वं निर्बाधं, जष्ट्वं प्रकृते भवत्येव इति भावः। एवं खलु। ततः समानशब्देन समासे कृते नाम ग्धिः इति साधितं खलु। तर्हि इदानीं समान इत्यनेन सह समासः भवति, समानाग्धिः, एवं रीत्या विग्रहः क्रियते। पूर्वं सूत्रं पठितमस्ति अस्माभिः, समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति सूत्रेण समानस्य सः नाम समानस्य स इति आदेशो भवति इति भावः। स ग्धि सग्धि इति रूपम् अत्र सिद्धं भवति। अतः यजुर्वेदे विशिष्य तत्र नमक चमकादि
पठनसमये उच्यते खलु सग्धिश्च मे। अतः तत्र प्रयुक्तः अयं प्रयोगः तस्मिन् घस्लादेशविधानाय प्रकृतप्रकरणे नाम अष्टाध्याय्यां प्रकृतप्रकरणे अपेक्षितं पठितमिदं बहुलं छन्दसि इति सूत्रं नूनम् अस्माभिः स्मर्तव्यम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। द्वितीयाध्यायस्य पादः स एव अस्ति चतुर्थः, परन्तु सूत्रम् अस्ति 28 अग्रे। पूर्वं तु 29 सूत्रं पठितम्। आम्, व्याख्याता सूत्रं प्रति इङ्गितं करोति हेमन्तशिशिरौ इति एतावत् उक्त्वा सूत्रं पठामः। भवन्तः यदि भवतां पुरतः अष्टाध्यायीं नाम अत्रत्याम् अष्टाध्यायीं यत्र इदं सूत्रं पठितं वर्तते पुरतः स्थापयन्ति यदि, अथवा भवतां बुद्धौ एव अष्टाध्यायी अस्ति तर्हि इतोपि प्रकरणम् अवगन्तुं सरलता भवति। आम्, तत्र सूत्रम् इत्थं भवति हेमन्तशिशिरावहोरात्रे तच्छन्दसि इति। सूत्रस्य पदच्छेदमादौ पश्यामः। हेमन्तशिशिरौ प्रथमाविभक्तेः द्विवचनान्तं भवति। हेमन्तशिशिरौ अहोरात्रे इति च अग्रिमं पदं भवति, सप्तम्यन्तम् इदं भवति। च इति अव्ययं भवति, छन्दसि इति सप्तम्यन्तं भवति। सम्यक्। हेमन्तश्च शिशिरञ्च इत्थं विग्रहः कर्तव्यः। हेमन्तश्च शिशिरः च इति न, हेमन्तश्च शिशिरञ्च। हेमन्तशब्दः प्रकृते पुल्लिङ्गे, शिशिरशब्दः नपुंसकलिङ्गे, तथापि परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति न भवति। प्रकृते हेमन्तशिशिरौ इत्येव उच्यते। सैव च व्यवस्था अत्र अस्माभिः पठनीया वर्तते। वस्तुतः परवल्लिङ्गतायाः अपवादः अत्र वयं पूर्ववल्लिङ्गत्वेन अथवा लिङ्गतात्वेन वयं पठन्तः स्मः इति मुख्यः विषयः। यं विषयं भवन्तः अचिरेण पूर्णतया स्फुटीकरिष्यन्ति। एवं खलु। प्रकृते अष्टाध्याय्याम् अत्रैव पूर्ववदश्ववडवौ इति सूत्रात् पूर्ववत् इत्यनुवर्तते। ततश्च परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यतः लिङ्गम् इति च अनुवर्तते। किं कथयति व्याख्याता इति पश्यामः। तदेव कथयति परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति प्राप्तं। नाम यः प्रयोगः स्वयं सूत्रकारेण व्यवहृतः हेमन्तशिशिरौ, तत्र द्वन्द्वः अस्ति इति कारणात् परवल्लिङ्गता प्राप्ता, परन्तु तथा नापेक्षिता, छन्दसि तथा नापेक्षितम् इति कृत्वा अयमारम्भः। तत्रापि हेमन्तशिशिरशब्दविषये, अहोरात्रशब्दविषये अपि अस्ति, तदपि वक्ष्यते। एवं खलु। अस्तु, तत्रापि अस्ति विचारः। अहश्च रात्रिश्च समासान्तटच् प्रत्ययः भवति, तत्र कथं पूर्वलिङ्गत्वं भवति इत्यादिकं सर्वं वयं लक्ष्यं पुरस्कृत्य विचारयिष्यामः। आम्, तर्हि व्याख्याता तु अग्रे साक्षात् गतः अग्रिमम् उदाहरणं प्रति। मूले सूत्रार्थत्वेन किम् उच्यमानं वर्तते तत् वयं पश्यामः। सूत्रार्थः अपि च अन्यविधा च या चर्चा वर्तते, उदाहरणानि च यानि वर्तन्ते, तानि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे अस्माभिः एतत् सूत्रसम्बद्धः अनुवृत्तिविचारः, विग्रहादिविचारः च कृतः। अतः अद्यतनपाठं वयम् अत्रैव उपसंहरामः। अग्रिमे पाठे वयं एतस्य सूत्रस्य अवशिष्टं विचारमादाय पुनः उपस्थिताः भवामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च वैदिकीप्रक्रियायाम् अस्माकं क्रमे द्वितीयस्य अध्यायस्य प्रथम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।